वागर्थविव सम्प्रक्तौ वागर्थप्रतिप्रतये जगतो पितरौ वन्दे पार्वती परमेश्वरौ। सर्वभ्यो नमो नमः। मम नाम प्रियदर्शिनी साहू। अहं केन्द्रीय संस्कृत श्री महाराजा रणवीर सिंह परिसरस्य छात्राध्यापिका अस्मि। मम अनुक्रमाङ्क 49 वर्तते। मम विषयस्य नाम पाठ्यचर्या निर्माणस्य प्रक्रिया। एकस्याः पाठ्यचर्यायाः निर्माणं प्रभावी शिक्षाव्यवस्था दृष्ट्या अत्यन्तरूपेण महत्त्वपूर्णः भवति। योगो हि अस्य अनुरूपेण एव एकस्य शिक्षाव्यवस्थाः सर्वाधिकरूपेण गतिविधीनां यथा समयसामर्थ्य पाठ्यक्रमस्य शिक्षणस्य मूल्याङ्कनस्य च व्यवहारनिर्धारणं भवति। यतोहि एतत् निर्माणम् भारकार्यमपि भवति। यतोहि पाठ्यचर्यानिर्माणसमये पूर्वानुभागानां शिक्षक-छात्र-परिस्थितीनां सामाजिकापेक्षाणां चातीनाम् आधारणम् अनिवार्यतया स्वीक्रियते। एतस्य व्यवस्था दृष्ट्या कस्यचिदपि पाठ्यचर्यानिर्माणे भवति। पाठ्यचर्यानिर्माणस्य प्रक्रिया चत्वारः पक्षाः महत्त्वपूर्णः भवति। यथा पाठ्यचर्यायाः आकार, पाठ्यचर्यायाः लेखनं, पाठ्यचर्यायाः कृते सज्जीकरणं कार्यान्वयनं च, पाठ्यचर्यायाः अवलोकनं, मूल्याङ्कनं, पुनरीक्षणं च। प्रथमतः पाठ्यचर्यायाः आकार। आकारस्य तत्र तात्पर्यं परिस्थितिः इति। सामान्यरूपेण विद्यार्थिनाम् अधिगमनक्षेत्राणां परिचयः कृत्वा एतस्याः पाठ्यचर्यायाः व्यावहारिकपरिस्थितीनां निर्धारणं क्रियते। एतत् निर्धारणं पाठ्यचर्याणाम् अभिकल्पः अपि उच्यते। एतस्मिन् अभिकल्पे छात्रशिक्षणापि वर्तमान अवस्थानं मूल्याङ्कनं परिचयः सामान्यतः भवति। पाठ्यचर्यायाः लेखनं विभिन्नपरिस्थितीनां विचारं कृते पूर्वानुभव च समीक्षा कृते समस्याः पाठ्यचर्यायाः लेखनं भवति। विशेषरूपेण अत्र शैक्षिकादेशस्य विषयवस्तूनां औपचारिकक्रियाविधीनां च निर्धारणं मुख्यं भवति। पाठ्यचर्यायाः कृते सञ्जीवनी। व्यवहारदृष्ट्या पाठ्यचर्यायाः मध्ये समन्वयतः समयचर्या सञ्जीवनं भवति। अस्मिन् पक्षे विशेषरूपेण पाठ्यचर्यायाः क्रयानुयस्य रूपरेखा निर्माणं क्षेत्रे स्थाप्यते। आवश्यकता सह क्रियते। पाठ्यचर्यायाः अवलोकनं, मूल्याङ्कनं, परीक्षणं च। अत्र अवलोकनस्य पाठ्यचर्यायाः क्रियान्वयनेन सह आलोचनम् इति। पुनः मूल्याङ्कनस्य तात्पर्यं योगात्मकदृष्ट्या पूर्वोक्तलक्ष्याः दृष्ट्या मूल्याङ्कनम् इति। धन्यवादः।